ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात्। ॐ नमः शिवाय। इति श्री शिव अष्टोत्तरशतनामावलिस्तोत्रम्। शिवो महेश्वरः शम्भुः पिनाकी शशिशेखराः वामदेवो विरूपाख्या कपर्धीनीललोहिताः शङ्करः शूलपाणिश्च कट्वाङ्गे विष्णुवल्लभाः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः शर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपालिकामारी अन्धकासुरसूदनः गङ्गाधरो ललाटाक्षकालकालाकृपानिधिः भीमः परशुहस्ताश्च मृगपाणिजटाधरः कैलासवासी कवची कठोरास्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मो धूलितविग्रहः सामप्रियास्वरमयास्त्रयी मूर्तिरणीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता धुर्धर्षो गिरीशो गिरिशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वी गिरिप्रियाः पृथ्वीवासः पुरारातिर्भगवान् प्रमदाधिपाः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणुरहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः कण्डपरशुरजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः उषदन्तभिदव्यग्रो दक्षध्वरहरो हरः भगनेत्रिभिदाव्यक्तो सहस्राक्षः सहस्रपात् अपवर्गप्रधोऽनन्तास्तारकः परमेश्वरः एवं श्रीशम्भुदेवस्य नाम्नामष्टोत्तरं शतम्। इति श्रीशिव अष्टोत्तरशतनामावलिस्तोत्रम् सम्पूर्णम्। ॐ नमः शिवाय।